सुतं देवं कंसचारुणमूर्धनं देवकी परमानन्दं कृष्णवन्दे जगद्गुरुः। अथाष्टमोऽध्यायः। श्री अर्जुनोवाच तं किं तद् ब्रह्म किमद्यन्तं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तमधिदैवं किमुच्यते अधियज्ञ कोत्र देहेऽस्मिन् मधुसूदनः प्राणे काले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परं स्वभावो ध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसङ्गितः गितः अधिभूतं चरो भावः पुरुषस्याधिदैवतम् अधियज्ञोऽहमेवात्र देहामृतां वरः अन्धकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रियाते स मद्भावं याते नास्त्यत्र संशयः यं यं वापि स्मरन् भावं यजन्ते कलेवरं तं तमेव वेति कौन्तेय सदा तद्भावभावितः अस्मान् सर्वेषु कालेषु मामनुस्मरः युध्य च मयार्पितमनोबुद्धिर्मामेस्यः संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिनः परमं पुरुषं दिव्यं याति च पार्थ नुचिन्तयन्। कविपुराणमनुशासितारस्मणोरणीयां शमनुस्मद्यः सर्वस्य दातारमचिन्त्य रूपमादित्यवर्णं तमसा परस्तात् प्रियाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव ध्रुवो मध्ये प्राणमाविश्य सम्यग् सतं परं पुरुषमुवैति दैव्यं यदक्षरं वदवेदविदो विदन्ति विशन्ति यद्यत्तयो वीतरागः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते परमपदं संग्रहेण प्रवक्ष्यसे। न सर्वद्वाराणि संयम्य मनोहृदये निरुद्य च मूर्धिन्यादायात्मनः प्राण मा स्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रियाते यजन्तेऽहं स याति परमं गतिम् अन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य च योगिनः मम वेत्य जन्म दुःखलयमाशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आब्रह्मण्वान्लोका पुनरावर्तिनोऽर्जुनः मम वेत्य तु कौन्तेय पुनर्जन्म न विद्यते सद्रयोगप्रियन्तः मह्यमहृद्य भ्रमणो विदुः रात्रियोगसहस्रान्तां योगहोरात्रविदो जनः अव्यक्ताव्यक्तयः सर्वः प्रभवात्या हरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामास एवायां भूत्वा प्रलीयते राजयागमे वस पार्थ प्रभवान्त्या हरागमे वारस्तस्मास्तु को भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यन्सु न विनश्यति व्यक्तोऽक्षरः युक्तास् तस्माहो परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स वरः पार्थ भक्त्या लभ्यस्त्वदन्यया यस्यान्तः स्थानि भूतानि येन सर्वमिदं जगत्ततां यत्र काले त्वनावृत्तिं च योगिनः प्रियातः यान्ति तं कालं प्रवक्ष्यामि भरतर्षभ अग्निर्ज्योतिर्यः शुक्लषण्मासा उत्तरायणं तत्र प्रियाता गच्छन्ति ब्रह्मविदो जनः धूमो रात्रिस्तथा कृष्णषण्मासा दक्षिणायनं तत्र चन्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गति हेते जगतः शाश्वते मते एकया यात्याना वृत्तिमन्या या वर्तन्ते पुनः
नैते श्रिते पार्थ जानन्ययोगे मुह्यन्ति कश्चन तस्मात् सर्वेषु वेकालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत्पुण्यफलं प्रदिष्टं यत्येतिः तत्सर्वमिदं विदित्वा योगे परं स्थानं वेति चाद्यम् ॐ श्री कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम नमोऽष्टमोऽध्यायः। श्रीकृष्णार्पणमस्तु।